स्वातन्त्र्यं स्वतन्त्रभारते आधुनिकयन्त्राणां वशं गम्यमानानां परतन्त्रबालकानाम् अन्यतमः अस्ति अस्य चलच्चित्रस्यापि कथानायकः। किम् अभवत्? किं करोति भवान्? हे मूर्ख, किं कुर्वन् अस्ति भवान्? तत्र भवतः अनुजा भवन्तम् आह्वयन्ती अस्ति, भवान् अत्र क्रीडायां मग्नः अस्ति, तस्याः श्वासरोगः अस्ति इति भवान् जानाति किल? भवान् मम पुत्रः इति वक्तुमेव लज्जा अस्ति। कथं सन्ति अस्मिन् काले बालकाः? हरि ओम् महोदय, अहं मम पुत्रं भवतः गृहे एकमासं यावत् त्यक्तुं शक्नोमि वा? मम पुत्र्याः चिकित्सार्थं वयम् आयुर्वेदचिकित्सालयं गच्छामः, अतः एव। आम्, निश्चयेन, सः अपि मम पौत्रः इव। पितामह, पश्यतु, मम दूरवाणी भग्नम् अभवत्। दृष्ट्वा न गच्छसि? अद्य पितामहस्य जन्मदिनं किल, सः कुत्रापि न दृष्टः। आम्, तस्य जन्मदिनमेव, किन्तु समानदिने तस्य पौत्रः दिवङ्गतः, अतः समुद्रतीरं गतवान् अस्ति। अच्छो एषः वा? एषः महोदयस्य पौत्रः वा? मम दूरवाणी मोहेन एव एषः मरणं प्राप्तवान् किल। अहो दुर्भाग्यम्। एवम् अस्माकम् एकैकस्यापि जीवने अपि मोहः कश्चन भवितुमर्हति, किन्तु वयं मोहवशगताः वा नो चेत् स्व अधीने स्मः वा इति आधारीकृत्येव वयं स्वतन्त्राः वा नो चेत् परतन्त्राः वा इति निर्णीक्रियते। इदानीम् अस्य कथायाः कथानायकः सुजितः स्वतन्त्रः जातः। भवन्तः